श्रेयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो तमेव प्रत्यक्षं ब्रह्मासि तमेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। यः ब्रह्मविदाप्नोति परमिति वाक्यं सूत्रभूतं सर्वस्य वल्यर्थस्य इत्यादिकमुक्त्वा तत्र सर्वसंसारधर्मातीत ब्रह्मस्वरूपमेव नान्यत् इति एतावत्पर्यन्तं तत्र सत्यं ज्ञानमनन्तं ब्रह्म इति तत्र लक्षणार्थम् इदमुच्यते, किन्तु परस्परं तेषां विशेषणत्वमपि वर्तते। नाम ब्रह्म विशेष्यं सत्यं ज्ञानमनन्तं ब्रह्म इत्येतेषां विशेषणत्वम् इत्युक्तम्। तत्तस्मिन्नेव ब्राह्मणवाक्योक्ते अर्थे एषा ऋगभ्युक्ता आम्नाता सत्यं ज्ञानमनन्तं ब्रह्म इति। ब्रह्मणो लक्षणार्थं वाक्यं। लक्षणस्य लक्षणं किं? लक्षणस्य कति दोषाः भवन्ति, के च ते इत्यादिकम् अस्माभिः ह्यः दृष्टम्। सत्यादीनि त्रीणि विशेषणार्थानि पदानि विशेष्यस्य ब्रह्मणः। तथा च त्रीणि सत्यं ज्ञानम् अनन्तम् इति त्रीणि यानि विशेषणार्थानि पदानि विशेष्यस्य ब्रह्मणः। अर्थात् विशेषणार्थानि नाम व्यावृत्त्यर्थानि इत्युक्तम्। सजातीयेभ्यः व्यावर्तकानि एतानि पदानि विशेष्यस्य ब्रह्मणः। विशेष्यं ब्रह्म विवक्षितत्वात् वेद्यतया। तथा च अत्र वेद्यतया विवक्षितं यद् ब्रह्म तस्य स्वरूपज्ञानाय इदमुच्यते। अतः विशेष्यं ब्रह्म भवति, ब्रह्म विशेष्यं भवति इत्यर्थः। अनन्तरं विशेषणविशेष्यत्वादेव सत्यादीनि एकविभक्त्यन्तानि पदानि समानाधिकरणानि। इतः आरम्भः कर्तव्यः। विशेषणविशेष्यत्वादेव नाम सत्यादीनां पदानां विशेषणत्वात्, एवमेव ब्रह्मपदस्य विशेष्यत्वात् सत्यादीनि एकविभक्त्यन्तानि पदानि। तत्र सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र सर्वेषामपि एकविभक्त्यन्तत्वं वर्तते। ब्रह्म इति पदं प्रथमा एकवचने वर्तते, एवमेव अन्यानि सत्यादीनि अपि तस्यामेव विभक्तौ वर्तन्ते। अतः सर्वेषामपि नाम विशेषणविशेष्ययोः सामानाधिकरण्यं भवति। यथा नीलोघटः इत्यत्र नीलः प्रथमाविभक्तौ, घटः अपि प्रथमाविभक्तौ वर्तते, सामानाधिकरण्यं वर्तते। तद्वदत्रापि समानविभक्त्यन्ततया प्रयुक्तत्वात् विशेषणविशेष्यत्वादेव सत्यादीनि एकविभक्त्यन्तानि वर्तन्ते। अतएव समानाधिकरण्यं तेषां वर्तते इत्यर्थः। तेनैव ज्ञायते विशेषणभावः तेषाम् इति। विशेषणविशेष्यत्वादेव सत्यादीनि एकविभक्त्यन्तानि पदानि समानाधिकरणानि।
सत्यादिभिः त्रिभिः विशेषणैः विशेष्यमाणं ब्रह्म विशेष्यान्तरेभ्यो निर्धार्यते। तत्र अग्रे विशेषणविशेष्यत्वे अग्रे तत्र उदाहरणम् उच्यते। यथा तत्र नीलं महत् सुगन्ध्युत्पलम् इति उदाहरणं दत्तं। तत्र नीलं महत् सुगन्धि उत्पलम्, तत्र अग्रे अस्ति वाक्यं पश्यन्तु। एवं हि तज्ज्ञानं भवति यदन्येभ्यो निर्धारितं यथा लोके नीलं महत् सुगन्ध्युत्पलमिति इत्यत्र उदाहरणं दत्तम्। तदुदाहरणं प्रथमं पश्यामः। नीलं महत् सुगन्ध्युत्पलम्, उत्पलमिति कमलमित्यर्थः, कमलजातीयं पुष्पं। तत् कथमस्ति? नीलं वर्तते, नीलम् उत्पलं, महदुत्पलं, सुगन्धि उत्पलं, तदेव नीलं महत् सुगन्धि उत्पलम् इत्युच्यते। अत्र बहूनि विशेषणानि सन्ति, एकं विशेष्यं वर्तते। तर्हि त्रीणि विशेषणानि, एकं विशेष्यपदम्। यथा इदानीं सत्यं ज्ञानमनन्तं ब्रह्म, तद्वदत्र नीलं महत् सुगन्धि उत्पलम्। अत्र कथमस्ति? सामानाधिकरण्यं वर्तते, समानविभक्तिमत्वं वर्तते सर्वेषां। सर्वमपि एकविभक्ति नाम प्रथमाविभक्ते विभक्तौ एव वर्तते, नीलं महत् सुगन्धि उत्पलम् इत्यपि। तथा च विशेष्यं यस्यां विभक्तौ वर्तते तस्यामेव विभक्तौ विशेषणान्यपि भवन्ति। तथा च सामानाधिकरण्यं तेषामस्ति। तथा च एतेषां नीलत्व महत्व सुगन्धित्व धर्माणां उत्पलरूपधर्मिणि अन्वयः। तथा च उत्पलं धर्मी नीलं महत् सुगन्धि अस्ति इति ज्ञायते। तद्वदत्र सत्यादिभिस्त्रिभिर्विशेषणैः विशेष्यमाणं ब्रह्म विशेष्यान्तरेभ्यो निर्धार्यते। तथा च तत्र यथा नीलं महत् सुगन्ध्युत्पलम् इत्यत्र नीलम् उत्पलम् इत्यनेन रक्त उत्पलात् व्यावर्तनम्, एवमेव महदुत्पलम् इत्यनेन लघु उत्पलात् व्यावर्तनम्, एवमेव सुगन्ध्युत्पलम् इत्युक्ते निर्गन्ध उत्पलात् व्यावर्तनम् इत्येवं रूपेण सत्यादिभिस्त्रिभिर्विशेषणैः, सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्रापि सत्यादिभिः त्रिभिः विशेषणैः विशेष्यमाणं ब्रह्म अर्थात् सम्बध्यमानं ब्रह्म विशेष्यान्तरेभ्यो निर्धार्यते। विशेष्यान्तराणि यानि भवन्ति तेभ्यः व्यावर्त्यते, तेभ्यः व्यावर्त्यते, भिद्यते इत्यर्थः। तर्हि भेदकं किम् इत्युक्ते विशेषणमेव। तर्हि विशेषणस्य प्रयोजनं तदेव भवति, स्वसजातीयेभ्यः व्यावर्तनमिति। अतः विशेष्यान्तरेभ्यः एतानि विशेषणानि ब्रह्म व्यावर्तयन्ति। अर्थात् असत्यरूपात्, अज्ञानरूपात्, शान्तरूपात् ब्रह्म व्यावर्त्यते। अतः सत्यं ज्ञानम् अनन्तं ब्रह्म इति त्रिभिर्विशेषणैः सम्बध्यमानं ब्रह्म विशेष्यान्तरेभ्यः निर्धार्यते। निर्धार्यते नाम व्यावर्त्यते इत्यर्थः। व्यावृत्तिरेव तत्र निर्धारः निश्चितो भवति, तस्य स्वरूपस्य निश्चयः भवति इत्यर्थः। तेभ्यः व्यावृत्ततया निर्धार्यते, अतः व्यावर्त्यते इति। एवं हि तज्ज्ञानं भवति यदन्येभ्यो निर्धारितम्। तत्र एवं हि इत्युक्ते एवं रूपेण तस्य फलमुच्यते। इतरव्यावृत्तेः तत्र किं फलम् इति चेत् बोध एव फलं, बोधः, तस्य पदार्थस्य स्वरूपबोधः। कथं तत्? एवं हि तज्ज्ञातं भवति यदन्येभ्यो निर्धारितम्। अर्थात् अन्येभ्यः व्यावृत्ततया सः पदार्थः ज्ञातो भवति। अतः अन्येभ्यः व्यावृत्तिः अपेक्षिता, तदानीं तस्य पदार्थस्य स्वरूपं ज्ञातं भवति। तज्ज्ञानाय विशेषणानि सहकुर्वन्ति। यदि ब्रह्म अन्येभ्यः निर्धारितं स्यात् तदानीम् एवं सति तद् ब्रह्म विशिष्य निर्णीतं भवति इत्यर्थः। अन्येभ्यः यदा ब्रह्म व्यावृत्तं भवति तदानीमेव विशिष्य तस्य स्वरूपनिर्धारणं कर्तुं शक्यते, विशिष्य ज्ञातं भवति। तदेव तस्य फलमस्ति, तदेव तस्य तात्पर्य अथवा प्रयोजनं वर्तते। एवं हि तज्ज्ञातं भवति यदन्येभ्यो निर्धारितम्। यथा लोके नीलं महत् सुगन्धि उत्पलमिति। तथा च बोद्धुम् इष्टं यद् वस्तु
तस्य बुभुत्सितस्य वस्तुनः विशेषणैः विशेषतः निर्धारणं भवति इत्यर्थः। नाम यस्य पदार्थस्य बोधः अपेक्षितः तस्य पदार्थस्य विशेषस्वरूपनिर्धारणं केन भवति इति चेत् विशेषणैः भवति। विशेषणैः विशेषतः तस्य निर्धारणं भवति। तदेव अत्र हि इत्यनेन सूचितम्। एवं हि इत्यनेन लोके विशेषणैः विशेषतः तस्य बुभुत्सितस्य पदार्थस्य स्वरूपनिर्धारणं यथा भवति तद्वदत्रापि सत्यादिभिर्विशेषणैः ब्रह्म विशेषतः निर्धारितं भवति। यथा लोके नीलं महत् सुगन्धि उत्पलम् इति, तथा च नीलं महत् सुगन्धि इति विशेषणैः उत्पलस्य स्वरूपम् अन्येभ्यः व्यावृत्तं यत् स्वरूपं तन्निर्धारितं भवति, तन्निश्चितं भवति, तज्ज्ञातं भवति। अयमेव बोधः विशेषणानां प्रयोजनं वर्तते इति। इदानीम् अत्र विशेषणविशेष्यभावः न भवितुमर्हति इति आक्षेपः भवति। इदानीम् आक्षिपति पूर्वपक्षी, विशेषणविशेष्यभावम् आक्षिपति पूर्वपक्षी। ननु विशेष्यं विशेषणान्तरं व्यभिचरद्विशेष्यते यथा नीलं रक्तं च उत्पलमिति। यदा हि अनेकानि द्रव्याणि एकजातीयानि अनेकविशेषणयोगीनि तदा विशेषणस्य अर्थवत्वम्। नहि एकस्मिन्नेव वस्तुनि विशेषणान्तर अयोगात् यथा असौ एक आदित्य इति तथा एकमेव च ब्रह्म न ब्रह्मान्तराणि येभ्यो विशेष्येत नीलोत्पलवत्। अतः अत्र विशेषणविशेष्यभावः न सम्भवति इति आक्षेप्तुः अभिप्रायः। ननु विशेष्यं विशेषणान्तरं व्यभिचरद्विशेष्यते। तत्र विशेषणविशेष्यभावः यः उक्तः सत्यादीनि पदानि विशेषणानि ब्रह्म इति पदं विशेष्यमिति, तादृशविशेषणविशेष्यभावः न सम्भवति इति सः आक्षिपति। ननु विशेष्यं विशेषणान्तरं व्यभिचरद् विशेष्यते। तत्र अंशद्वयम् उच्यते। अत्र आक्षेप्ता पूर्वपक्षी अंशद्वयमादाय आक्षिपति। किमिति? विशेष्यं विशेषणान्तरं व्यभिचरद् विशेष्यते। अर्थः विशेष्य नाम विशेष्यं यद्वर्तते तद्भिन्नः कश्चन तत्सजातीयः कश्चन धर्मी भवेत्। अनन्तरं तस्मिन् विशेषणान्तरं किञ्चित् भवेत्। कश्चन धर्मः भवत्येव, तर्हि एतद्भिन्नधर्मः कश्चन भवेत् तत्र। उदाहरणार्थं यथा लोके नीलं महत् सुगन्ध्युत्पलम् इति प्रयोगः वर्तते। किमर्थम् एतावन्ति विशेषणानि प्रयुक्तानि? यतः तत्र नीलम् उत्पलम् इत्युक्ते तत्र रक्त उत्पलमिति अस्ति लोके, तद्भिन्नं नीलोत्पलभिन्नं किञ्चित् रक्तोत्पलं वर्तते। पश्यन्तु, अत्र अंशद्वयमस्ति। एकं तावत् विशेष्य सजातीयं किञ्चित्, अर्थात् उत्पलं विशेष्यमत्र तत् सजातीयं विशेषान्तरं किञ्चिदस्ति। विशेषान्तरं नाम किञ्चित् पदार्थान्तरं वर्तते, तत् सजातीयम् अस्ति इत्यर्थः। अनन्तरम् अस्मिन् उत्पले नीलत्वं वर्तते, तस्मिन् उत्पले तावत् रक्तत्वं वर्तते। तर्हि किं ज्ञातम्? कदा विशेषणस्य सार्थक्यं भवति? यदि विशेष्य सजातीयं किञ्चित् वर्तते तच्च अन्येन धर्मेण विशिष्टं भवति, तदानीं विशेषणं प्रयुक्तुं शक्यते। अर्थात् उत्पलद्वयं वर्तते, किञ्च तस्मिन् द्वितीये उत्पले अत्र अविद्यमानः कश्चन अन्यः धर्मः वर्तते। तदानीं तस्य व्यावर्तनाय नीलम् इति विशेषणं योज्यते। तर्हि उत्पलं किञ्चिदन्यदस्ति, नीलत्व भिन्नधर्मविशिष्टतया तद्वर्तते, अतः तस्य व्यावर्तनाय अर्थात् रक्तोत्पलस्य व्यावर्तनाय
नीलमुत्पलम् इति विशेषणं प्रयुज्यते तदानीं तस्य विशेषणस्य सार्थक्यम् तथा अत्र अस्ति वा इति पूर्वपक्षी पृच्छन्नस्ति ननु विशेष्यं विशेषणान्तरं व्यभिचरत् अर्थात् विशेष्यं यद्वर्तते ब्रह्म तद् विशेषणान्तरं व्यभिचरत् विशेष्यते यदि विशेषणान्तरतया नाम विशेषणान्तरं विशेषणान्त नाम अन्यविशेषणेन विशिष्टं सद् यदि वर्तते अथवा भवितुमर्हति तदानीमेव विशेषणं दातव्यं भवति कुतः एतादृशमिदम् इति वक्तव्यम् इतरव्यावर्तनाय तर्हि इतरत् किञ्चित् भवेदेव किञ्चित् विशेषणविशिष्टतया अन्यत् किञ्चित् भवेत् तदानीम् अनेन विशेषणेन अयं पदार्थः तस्मात् पदार्थात् विशेषतः निर्धारयितुं शक्यते तथा पृच्छति विशेष्यं विशेषणान्तरं व्यभिचरत् विशेष्यते यत्र विशेष्य जातीयं किञ्चित् वस्तु विशेषणान्तरं व्यभिचरद् वर्तते तदानीमेव यथा तत्र उदाहरणं दीयते यथा नीलं रक्तं च उत्पलमिति नीलमुत्पलं रक्तमुत्पलम् इति अर्थात् नीलमुत्पलं रक्तमुत्पलं पश्यन्तु अत्र उत्पलद्वयं वर्तते अपि च नीलत्वविशिष्टमेकमुत्पलं रक्तत्वविशिष्टमेकमुत्पलम् अतः केवलम् उत्पलम् इति उक्ते सति नीलम् उत्पलं वा रक्तमुत्पलं वा इति स्वरूपतः तस्य ज्ञानं न भवति इत्यतः विशिष्य तस्य निर्धारणं कृतं न भवति इत्यतः नीलम् उत्पलम् इत्युच्यते कुतः रक्तत्वविशिष्ट उत्पलस्य व्यावर्तनाय तथा किं जातं विशेष्यं विशेषणान्तरं व्यभिचरत् विशेष्यते तदानीमेव एकं विशेषणं तत्र योज्यते तत्सजातीयपदार्थस्य व्यावर्तनाय यथा नीलमुत्पलम् इति उदाहरणं दत्तं तदेव विव्रियते यदा हि अनेकानि द्रव्याणि एकजातीयानि अनेकविशेषणयोगीनि तदा विशेषणस्य अर्थवत्वम् एतेन किं वक्तुमिष्टं तेन इति आक्षेप्ता वदति यदा हि अनेकानि द्रव्याणि द्रव्याणाम् अनेकत्वं भवेत् एकं न भवेत् इत्यर्थः एक एव पदार्थश्चेत् न भवति अनेकत्वं भवेत् अनेकानि द्रव्याणि एकजातीयानि तदपि कथं भवेत् एकजातीयानि द्रव्याणि भवेयुः अनेकविशेषणयोगीनि विशेषणेऽपि अनेकत्वं भवेत् पदार्थेष्वपि अनेकत्वं नाम सजातीयं किञ्चित् भवेत् अनन्तरं विशेषणं यद् भवति तादृशविशेषणयोगिनि अनेकविशेषणयोगिनि भिन्नभिन्नविशेषणयोगिनि इत्यर्थः तदा विशेषणस्य अर्थवत्वं तदानीम् अर्थवत्वं तदानीं प्रयोजनवत्वं सप्रयोजनं भवति विशेषणं किं खलु कुतः व्यावर्त्यं किञ्चिदस्ति इत्यर्थः नीलमुत्पलम् इत्युक्ते सति नीलरूपविशेषणे विशेषणस्य किं प्रयोजनं व्यावृत्ति तर्हि अस्य विशेषणस्य व्यावर्त्यं किञ्चिदस्ति किं तत् रक्तोत्पलम् अतः यदा अनेकानि द्रव्याणि एकजातीयानि अनेकविशेषणयोगीनि तदा विशेषणस्य अर्थवत्वं भवति अर्थवत्वं स्यादित्यर्थः तस्य व्यतिरेकः उच्यते इदानीं व्यतिरेकः नाम यदि एवं नास्ति चेत् अर्थवत्वं न सम्भवति इत्यर्थः न हि एकस्मिन्नेव वस्तुनि तर्हि एतद्विरुद्धमुच्यते व्यतिरेकः यदि एकस्मिन्नेव वस्तुनि विशेषणान्तर अयोगात् यथा असौ एकानित्य इति नाम तत्सत्त्वे तत्सत्त्वं तदभावे तदभावः तर्कः उच्यते यदि अनेकानि द्रव्याणि वर्तन्ते अनेकविशेषणयोगीनि सन्ति तर्हि विशेषणस्य प्रयोजनवत्वं यदि तन्नास्ति तदभावे तदभावः यदि अनेकत्वं नास्ति द्रव्याणाम् अनेकविशेषणयोगित्वं नास्ति तदानीं विशेषणस्य अर्थवत्वं न भवति तदेव उच्यते न हि एकस्मिन्नेव वस्तुनि तर्हि अनेकानि द्रव्याणि भवेयुः तत्र वस्तु एकमेव चेत् द्रव्यान्तरं नास्ति चेत् न हि एकस्मिन्नेव वस्तुनि विशेषणान्तर अयोगात् तर्हि एकस्मिन्नेव वस्तुनि विशेषणान्तरम् उपयोक्तुं न शक्यते नाम यद्वर्तते तद्भिन्नतया किमपि न वक्तुं न शक्यते अतः विशेषणान्तर अयोगात् यथा असौ एक आदित्यः इति उदाहरणार्थं
सो पूर्वपक्षी वदति यथा इदानीम् आदित्यः एकः सूर्यः एक एव तर्हि व्यावर्त्यं किमपि आदित्यभिन्नं किञ्चित् नोपलभ्यते एवं खलु यतः आदित्यः एक एव आदित्यः तर्हि व्यावर्त्यः तत्सजातीयः सूर्यान्तरविशेषो नास्ति भिन्नसूर्यः नास्ति अतः इदानीं तस्मिन् विशेषणानां प्रयोगः भवितुं नार्हति कुतः व्यावर्त्यं किञ्चित् नास्ति खलु अतः स वदति पूर्वपक्षी यथा असौ एकः आदित्यः इति असौ एकः आदित्यः इत्युक्ते अत्र एकत्वमिति यद्विशेषणं प्रदत्तं तथा च तदानीं तस्य प्रयोजनं न भवति तस्य विशेषणस्य प्रयोजनं न भवति यतः एक एव सः तर्हि द्वितीयात् तस्य व्यावृत्तिः नापेक्षिता अस्ति द्वितीयपदार्थान्तरमेव नास्ति तर्हि अस्य विशेषणस्य इदानीं प्रयोजनवत्वं नास्ति अतः विशेषणमिति कदा उच्यते अन्यद् व्यावर्तयति चेदेव उच्यते तर्हि यः पदार्थः एक एव लोके विद्यते न तु पदार्थान्तरं विद्यते विशेषणयोगित्वं तस्य न सम्भवति अत एव अन्येभ्यः विशेषणेभ्यः तस्य व्यावर्तनाय विशेषणस्य प्रयोगः न कर्तव्यः तस्य प्रयोजनं न भवति इति व्यतिरेकोऽपि प्रदर्शितः न हि एकस्मिन्नेव वस्तुनि उदाहरणार्थम् अत्र ब्रह्मवस्तु एकमेव वर्तते अतः एकस्मिन्नेव वस्तुनि विशेषणान्तर अयोगात् यथा असौ एकः आदित्यः इति तद्वदत्रापि सत्यादीनि पदानि व्यर्थानि भवन्ति विशेषणतया अतः एकमेव ब्रह्म तदेव उच्यते तथा दार्ष्टान्तिके तस्य समन्वयः क्रियते तथा एकमेव च ब्रह्म एकमेव सदेव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इत्युच्यते छान्दोग्ये तर्हि स एकः इत्यपि उच्यते तर्हि सर्वत्रापि ब्रह्मणः अद्वितीयत्वं प्रतिपाद्यते तादृश अद्वितीयस्य ब्रह्मणः तथा एकमेव च ब्रह्म न ब्रह्मान्तराणि द्वितीयं ब्रह्म इति नोपलभ्यते तत्सजातीयं यदि तत्सजातीयं किञ्चित् ब्रह्मान्तरं वर्तते यथा इदानीं घटस्य व्यावृत्तिं किञ्चित् घटान्तरं भवति तत्सजातीयं तदपि मृत्तिकया एव निर्मीयते तथा च केवलं घटः इति उक्ते सति कः घटः इति नैव ज्ञायते तर्हि कः घटः इति विशेषतया निर्धारणार्थं रक्तो घटः इति वक्तव्यं स्यात् कुतः अन्ये घटाः नीलघटाः अथवा पीतघटाः अथवा श्वेतघटाः तदर्थम् एतादृशविशेषणान्तरेभ्यः व्यावर्तनाय नीलो घटः इति वा रक्तो घटः इति वा केनचित् विशेषणेन तस्य विशेष्यस्य व्यावृत्तिः अन्येभ्यः तत्सजातीयेभ्यः कर्तव्यः भवति किन्तु पदार्थ एक एव वर्तते चेत् कस्मात् तस्य व्यावृत्तिः अपेक्षिता कर्तव्या भवति केनचिदपि न अतः ब्रह्म एकमेवाद्वितीयं वस्तु इति उपनिषदा प्रतिपाद्यते तादृशस्य ब्रह्मणः तत्सजातीयेभ्यः व्यावृत्तिः इति नापेक्षिता एव तर्हि व्यावृत्तिरेव नापेक्षिता चेत् विशेषणस्यापि प्रयोजनवत्वं न भवति अत एव विशेषणं व्यर्थं भवति अत एव अत्र इदानीं सत्यादीनि यानि त्रीणि पदानि विशेषणानि इत्युच्यते तेषां वैयर्थ्यं तथा एकमेव च ब्रह्म न ब्रह्मान्तराणि येभ्यो विशेष्येत नीलोत्पलवत् यथा तत्र नीलोत्पलम् इत्यत्र दृष्टान्तस्थले नीलम् उत्पलम् इति वर्तते तत्र तु उत्पलानि भिन्नानि नाम बुभुत्सित उत्पलं यद्वर्तते तादृश उत्पलात् भिन्न उत्पलमपि उपलभ्यते भिन्न विशेषणान्यपि उपलभ्यन्ते अत एव नीलमुत्पलम् इति नीलत्वविशिष्टतया इदमुत्पलम् अन्येभ्यः व्यावृत्यते तत्र तु विशेषणस्य प्रयोजनत्वम् अस्ति किन्तु स्वयं विशेष्यपदार्थः एक एव तर्हि तस्य कथं विशेषणत्वं सम्भवति नाम विशेषणसम्बन्धः कथं सम्भवति इति पूर्वपक्षिणा आक्षेप्यते तथा च आदित्यजातीयस्य द्वितीयस्य अभावात् आदित्ये विशेषणानि न प्रयुज्यन्ते नाम विशेषणस्य प्रयुक्तस्य विशेषणस्य सार्थक्यं न भवति इत्यर्थः तद्वदत्रापि ब्रह्मणि प्रयुक्तानां सत्यादीनां पदानां विशेषणानां सार्थक्यं न भवति इति चेत् न इति निराकरणं क्रियते न लक्षणार्थत्वाद् विशेषणानाम् अर्थात्
लक्षणार्थत्वाद् विशेषणानाम् एवं नास्ति नाम विशेषणानाम् अत्र प्रयोजनं नास्ति इति न किं प्रयोजनं लक्षणार्थत्वाद् अत्र विशेषणानि इत्युक्ते मुख्यविशेषणत्वं तेषां नास्ति इति सिद्धान्तः अर्थात् विशेषणार्थत्वमेव नाम तस्य विशेषणार्थमेव तस्य विशेषणानां प्रयोगः नास्ति अपि तु अत्र लक्षणार्थत्वात् इति पूर्वमेव अस्माभिरुक्तम् इत्यर्थः आदौ तदेव उक्तं सत्यं ज्ञानम् अनन्तम् इति लक्षणार्थानि एतानि पदानि इत्युक्तं तर्हि कोऽर्थः यथा विशेषणानि व्यावर्तनं कुर्वन्ति तद्वदत्र परस्परम् असम्बद्धानि सत्यादीनि पदानि ब्रह्मणः स्वरूपं बोधयन्ति यथा विशेषणानि तत्र विशेषणे किञ्चित् साम्यं वर्तते नाम विशेषणांशे किञ्चित् साम्यम् अस्ति अत्र सत्यादीनि पदानि विशेषणानि इति कुतः स्वीकृतम् इत्युक्ते केवलं विशेषणानि एतानि इति न लक्षणार्थानि तेषां प्रयोजनं तु लक्षणं नाम स्वरूपं बोधयति खलु तदेव तस्य स्वरूपं भवति तादृशम् अत्र प्रयोजनम् अपेक्षितं किन्तु तत्र लक्षणं चेत् कथं भवति सर्वं मिलित्वा एकं भवति यथा तत्र परस्परसम्बन्धोऽपि भवति यथा तत्र शीतस्पर्श तत्र रूपरहितस्पर्शवान् वायुः इत्यत्र रूपरहितत्वे सति स्पर्शवत्वं वायोर्लक्षणम् अत्र यद्यपि दलद्वयमस्ति अत्र रूपरहितस्पर्शवान् वायुः इति रूपरहितत्वे सति स्पर्शवत्वम् इत्यस्ति केवलरूपवत्वं वायोः रूपरहितत्वं वायोः लक्षणं न भवति एवमेव केवलस्पर्शवत्वमपि वायोः लक्षणं न भवति अतः तत्र रूपरहितत्वे सति स्पर्शवत्वम् इति मिलित्वा एकं तत् तर्हि प्रत्येकमन्वयः नास्ति वायुना साकं प्रत्येकं तद् लक्षणं न भवति तद् मिलित्वा लक्षणं भवति अत्र तु सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र तु प्रत्येकमन्वयः वर्तते सत्यं ब्रह्म ज्ञानं ब्रह्म अनन्तं ब्रह्म इति प्रत्येकमन्वयः अपि वर्तते तर्हि विशेषणानाम् एवं प्रत्येकमन्वयः भवति तर्हि तस्मिन् अंशे विशेषणत्वम् अर्थात् पृथक् अन्वये विशेषणत्वं प्रयोजनं तु लक्षणमेव इदं नाम लक्षणार्थं नाम स्वरूपनिर्धारणमेव तर्हि कश्चन विशेषः वर्तते लक्षणविशेषणयोः तत् किमिति अग्रे उच्यते तथा च लक्षणार्थत्वात् विशेषणानाम् इदं तु मनसि स्थापनीयं यद्यपि विशेषणानि इत्युक्तं तथापि प्रयोजनं तु लक्षणमेव नायं दोषः अतः अयं दोषो नास्ति इति सूत्ररूपेण परिहारः उक्तः तस्य विवरणं क्रियते कस्मात् नाम कथमेवं भवति यस्मात् लक्षणार्थप्रधानानि विशेषणानि न विशेषणप्रधानान्येव सत्यादीनि पदानि विशेषणानि इत्युक्तं किन्तु एतानि विशेषणानि विशेषणप्रधानानि न अर्थात् मुख्यविशेषणत्वम् अथवा मुख्यविशेषणपरत्वं नास्ति एतेषां विशेषणानाम् अपि तु लक्षणार्थप्रधानान्येव एतानि विशेषणानि लक्षणार्थप्रधानानि न तु मुख्यविशेषणार्थप्रधानानि विशेषणरूपेण वर्तमानाः चेदपि तेषां प्रयोजनं तु लक्षणमेव कः पुनर्लक्षणलक्ष्ययोः विशेषणविशेष्ययोर्वा विशेषः इति तर्हि विशेषणार्थानि न नाम मुख्यविशेषणपरत्वं नास्ति अपि तु लक्षणार्थपरत्वं वर्तते इति उच्यते भवद्भिः को भेदः कः पुनर्लक्षणलक्ष्ययोः विशेषणविशेष्ययोर्वा विशेषः विशेषो नाम को भेदः अनयोः लक्ष्यलक्षणयोः अनन्तरं विशेषणविशेष्ययोः मध्ये को भेदः अस्ति उच्यते समानजातीयेभ्य एव निवर्तकानि विशेषणानि विशेष्यस्य लक्षणं तु सर्वत एव यथा अवकाशदात्राकाशमिति लक्षणार्थं च वाक्यम् इत्यवोचाम इदानीं तयोर्मध्ये को भेदः इत्युच्यते सत्यादीनि विशेषणपदानि लक्षणार्थरूपाण्येव न तु मुख्यविशेषणपराणि इत्युक्तं तर्हि सत्यादिविशेषणैः
किं क्रियते नाम विशेषणानाम् अनन्तरं लक्षलक्षणयोः विशेषणविशेषयोः को भेदः इति पृष्टम्। तदानीम् उच्यते समानजातीयेभ्य एव निवर्तकत्वं विशेषणानां प्रयोजनं भवति। नाम विशेषणानि इत्युक्ते मुख्यविशेषणपरत्वं स्वीक्रियते चेत् केवलं समानजातीयेभ्यः व्यावर्तनं कुर्वन्ति इति स्वीकर्तव्यं भवति। लक्षणस्य तु तथा नास्ति। लक्षणस्य सर्वत एव व्यावर्तनं। सर्वतः नाम कोऽर्थः? स्वसजातीयेभ्यः स्वविजातीयेभ्यश्च व्यावर्तयति लक्षणम्। अतः मुख्यविशेषणपरत्वं नास्ति, तत्र लक्षणपरत्वमेव वर्तते, लक्षणार्थपरत्वमेव वर्तते इत्यस्य कोऽर्थः? एतेषां विशेषणानां मुख्यं प्रयोजनं तु सर्वेभ्यः व्यावर्तनम्। अतः विशेषणरूपेण नाम विशेषणस्य यत् प्रयोजनं तत् प्रयोजनमुद्दिश्यैव एतेषां विशेषणानां प्रयोगः न कृतः, अपि तु लक्षणार्थतया अर्थात् सर्वेभ्यः व्यावृत्तस्वरूपं यद्वर्तते ब्रह्मणः तद्विज्ञानाय। किन्तु अत्र एकः विशेषः अस्ति। कः विशेषः इति चेत् इदं त्रयमपि मिलित्वा एकं लक्षणं न, अपि तु प्रत्येकमन्वयः अपि वर्तते ब्रह्मणि। अतः प्रत्येकपर्यवसायित्वम् एतेषाम् अस्ति। स्वातन्त्र्येण एकैकमपि विशेषणं तस्य लक्षणं भवितुमर्हति। अतः सत्यत्वे सति ज्ञानत्वे सति अनन्तत्वं ब्रह्मणः लक्षणमिति न, अपि तु सत्यं ब्रह्म, ज्ञानं ब्रह्म, अनन्तं ब्रह्म इति प्रत्येकमपि तस्य अन्वयः विशेष्येण साकं भवति इति कृत्वा अत्र लक्षणपरकत्वम् एतेषां स्वीक्रियते, न तु मुख्यविशेषणपरत्वम्। स्वरूपे नाम तत्र इदानीं परस्परम् अन्वयः तेषां नाम परस्परं सम्बन्धः नास्ति एतेषां त्रयाणाम् इति कृत्वा विशेषणत्वम्, किन्तु सर्वेभ्यः इतरेभ्यः व्यावर्तनमेव प्रयोजनमिति कृत्वा लक्षणत्वं तेषाम् इत्यर्थः। मुख्यं तु प्रयोजनं लक्षणमेव, नाम सर्वतः व्यावृत्तस्वरूपनिर्धारणमेव एतेषां प्रयोजनं। परस्परं सम्बन्धः नास्ति इति कृत्वा विशेषणत्वं तेषाम् उक्तम्। तदर्थमेव अत्र विशेषणानि इत्युक्तं, न तु मुख्यविशेषणपरत्वं तेषां, यथा नीलं महत् सुगन्धित्फलम् इतिवत्। तत्र परस्परं भेदः परस्परं सम्बन्धः नास्ति इत्यर्थः। नीलं महत् सुगन्धित्फलम् इत्युक्ते नीलत्वे सति महत्त्वे सति इत्युक्ते परस्परं नास्ति, प्रत्येकमपि विशेष्येण साकम् अन्वयं प्राप्नोति, विशेष्येण साकम्। तद्वदत्रापि सत्यादीनि पदानि विशेष्यभूतब्रह्मणा साकं तत्र स्वातन्त्र्येण अन्वयं प्राप्नुवन्ति इत्यतः विशेषणानि भवन्ति। तथापि लक्षणपरकत्वमेव तेषाम् इति लक्षणं तु सर्वतः एव। यथा अवकाशदात्राकाशम् उदाहरणं दीयते। अवकाशदातृत्वम् आकाशस्य लक्षणम्। प्रदातृ आकाशः। यः अवकाशप्रदाता वर्तते सः आकाशः। तर्हि तस्य कोऽर्थः? क्षम्यताम्। अवकाशप्रदातृत्वम् आकाशस्य लक्षणम्। अवकाशो नाम स्पेस्। तर्हि सर्वस्यापि वस्तुनः पदार्थस्य अवकाशं ददाति। अतः तदेव तस्य लक्षणं भवति। कथं? तत्र अन्येभ्यः सर्वेभ्योऽपि जलादिभ्यः नाम भूतत्व सामान्येन सजातीयानि भवन्ति जलादीनि। अतः तेभ्यः व्यावर्तनं करोति इदं लक्षणम् अवकाशप्रदातृत्वमिति। अनन्तरं भूतत्वेन सदृशात् पृथिव्यादेः भेदं करोति, अत एव तस्य स्वसजातीयेभ्यः व्यावर्तनम्। अनन्तरम् आत्मादेश्च, आत्मादयः विजातीयाः भवन्ति आकाशस्य, तेभ्यः अपि आत्मादिभ्यः आत्मा मनः दिक् कालः एतेभ्यः तत्र भूतत्वं नास्ति। भूतत्वं यत्र वर्तते वायौ तेजसी जले पृथिव्याञ्च, तादृशचतुर्भ्यः भूतेभ्यः सजातीयेभ्यः व्यावर्तनमपि करोति। एवमेव आत्मादिभ्यः अपि विजातीयेभ्यः व्यावर्तनं करोति। अतः सजातीयविजातीयेभ्यः पदार्थेभ्यः सर्वतः व्यावृत्तस्वरूपं यद् बोधयति तदेव लक्षणं भवति। यथा अवकाशदात्राकाशम् इति। तद्वदत्रापि सत्यादीनि पदानि सर्वेभ्यः
व्यावृत्तस्वरूपं बोधयति। लक्षणार्थं च वाक्यम् इत्यवोचाम। पूर्वमेव अस्माभिः अत्र मुख्यविशेषणपरत्वं नास्ति, अपि तु लक्षणार्थत्वमेव इत्युक्तं पूर्वम् इत्यवोचाम। पूर्वमेव अस्माभिः उक्तं खलु इत्यर्थः। तत्र मध्ये शङ्का भवितुमर्हति। किमिति? पूर्वपक्षिणा यः आक्षेपः कृतः विशेषणविशेष्यभावः न सम्भवति इति, तत्र सिद्धान्तिना प्रष्टव्यं किं भवता किम् आक्षिप्यते? मुख्यविशेषणपरत्वम् एतेषाम् आक्षिप्यते वा सत्यादीनां पदानाम्, अथवा तत्र समानजातीयव्यावर्तकमात्ररूपम् औपचारिकमपि? अर्थात् मुख्यम् औपचारिकमिति द्वयं भवति। मुख्यविशेषणपरत्वं नाम सत्याद्यर्थानां समानजातीयमात्रव्यावर्तकत्वं मुख्यविशेषणपरत्वं नाम विशेषणानां समानजातीयव्यावर्तकत्वमेव वर्तते, तत्रापि मुख्य विशेषणत्वम् औपचारिकविशेषणत्वम् इत्यस्ति। अनयोर्मध्ये कस्य आक्षेपः भवता क्रियते? किं सत्यादिपदानि मुख्यविशेषणानि ब्रह्मणः भवितुं नार्हन्ति इति वा, अथवा औपचारिकविशेषणान्यपि भवितुं नार्हन्ति इति वा इति प्रश्नः। तदानीं तेन वक्तव्यं पूर्वपक्षिणा, यदि तत्र प्रथमविकल्पः स्वीक्रियते, किमिति? मुख्यविशेषणपरत्वं न सम्भवति सत्यादीनां पदानाम् इति चेत् इष्टापत्तिर्नाम सत्यं तथैव अस्माभिरपि स्वीक्रियते। यदि द्वितीयम् आक्षिप्यते नाम गौणं नाम औपचारिक समानजातीयव्यावर्तकत्वं विशेषणानां न सम्भवति इति, तदानीमुच्यते तत्तु अत्र सम्भवति। कथं सम्भवति? यतः ब्रह्मणः स्वसमानजातीयवस्त्वन्तरं नास्ति चेदपि तदादाय खलु भवता आक्षिप्यते। ब्रह्मणः स्वसमानजातीयं वस्त्वन्तरं नास्ति, एकमेवाद्वितीयम् इति। अतः तादृशस्य अद्वितीयस्य ब्रह्मणः वस्त्वन्तराभावे विशेषणस्य कथं प्रयोजनम् इति भवता आक्षिप्यते। इदानीम् औपचारिकविशेषणत्वम् इति अस्माभिः स्वीक्रियते चेत् तदानीं तु कल्पितभेदमादायापि यथा अव्याकृत भूताकाशकालादि लक्षणब्रह्मान्तराणि अत्र प्राप्यन्ते, तथा च कल्पितभेदमादाय अत्र औपचारिक समानजातीयव्यावर्तकत्वं विशेषणस्य भवितुमर्हति। अतः तत्र दोषो नास्ति इति अत्र परिहारः वक्तुं शक्यः। तथा च आक्षेप्ता तत्र यदि मुख्यविशेषणपरत्वम् आक्षेपते अस्माकम् इष्टापत्तिः, अस्माभिरपि एतेषां सत्यादीनां पदानां मुख्यविशेषणपरत्वं न स्वीक्रियते, लक्षणपरत्वमेव स्वीक्रियते। औपचारिकविशेषणत्वं तु तेन आक्षेप्तुं न शक्यते, यतः पदार्थान्तरं नास्ति इति वक्तुं न शक्यते। कल्पितभेदवादाय अस्माभिः यथा तत्र प्रतिबिम्बसूर्यः यः वर्तते सः अथवा अम्बरस्थः सविता सत्यः इति एकम् उदाहरणमस्ति। अम्बरस्थः सविता सत्यः एकैव सूर्यः, अतः तस्य विशेषणानि भवितुं नार्हन्ति, विशेषणानां वैयर्थ्यप्रसङ्गः इति भवता प्रदर्श्यते। तथा नास्ति। लोके एकस्यापि सूर्यस्य विशेषणानां प्रयोगः क्रियते इति दृश्यते लोके। कथम्? अम्बरस्थः सूर्यः सत्यः इति एकः प्रयोगः वर्तते। तत्र अम्बरस्थः नाम कोशः आकाशे विद्यमानः सूर्यः सत्यः इत्यस्य कः आशयः भवति? प्रतिबिम्बितः यः सूर्यः वर्तते सः मिथ्या इत्यर्थः। प्रतिबिम्बितसूर्यः इत्यस्य अर्थः जले प्रतिबिम्बते यः सूर्यः। तर्हि इदानीं किं जातम्? आकाशे विद्यमानः एकः सूर्यः, अपरश्च सूर्यः जले प्रतिबिम्बितः इति कल्पितभेदं स्वीकृत्य अत्र अम्बरस्थः सूर्यः इति अम्बरस्थत्वं विशेषणतया दीयते। तर्हि एक एव पदार्थश्चेदपि एवं रूपेण कल्पितभेदमादायापि तस्य निवारणाय, अर्थात् प्रतिबिम्बितसूर्यस्य सत्यत्वनिराकरणाय अम्बरस्थस्यैव नाम सत्यभूतस्यैव सत्यत्वख्यापनाय च अम्बरस्थः सूर्यः सत्यः इति विशेषणप्रयोगः भवितुमर्हति। तथा च अत्र औपचारिकविशेषणत्वं तस्य सम्भवति। तस्मिन् पक्षे तु सत्यादीनामपि एतादृश
औपचारिकविशेषणत्वं सम्भवति इति कृत्वा प्रयोजनं तु लक्षणमेव लक्षणपरकत्वमेव तेषां लक्षणार्थपरकत्वम् एतेषां पदानाम् इति कृत्वा एतत् सम्भवति इति आक्षेपस्य निराकरणम्। तथा च लक्षणार्थञ्च वाक्यमित्यवोचाम। इदं वाक्यं तु लक्षणपरकमेव न तु मुख्यविशेषपरकम् इत्यर्थः। सत्यादिशब्दाः न परस्परं सम्बध्यन्ते परार्थत्वात् विशेष्यार्था हि ते। सत्यादिशब्दाः न परस्परं सम्बध्यन्ते अर्थात् यथा लक्षणे परस्परसम्बन्धः भवति अथवा द्वेधापि भवितुमर्हति एवमपि सम्भवति परस्परसम्बन्धः परस्परविशेषणविशेष्यभावोऽपि भवति न तथा एतेषां वर्तते। परस्परनिरपेक्षतया एव ते ब्रह्मस्वरूपं समर्पयन्ति बोधयन्ति। सत्यं ब्रह्म इत्युक्ते सत्यपि ब्रह्मणः स्वरूपं ज्ञायते तत् अन्यसापेक्षं न। अतः सत्यं ब्रह्म ज्ञानं ब्रह्म इत्युक्ते परस्परसम्बन्धः परस्परसंसर्गपरकत्वम् एतेषां नास्ति इत्यर्थः। सत्यादिशब्दाः न परस्परं सम्बध्यन्ते परार्थत्वाद् विशेष्यार्था इति। परार्थत्वात् नाम अन्यविशेष्यभूतस्य ब्रह्मणः स्वरूपबोधनायैव ते अत्र वर्तन्ते इति कृत्वा परार्थत्वात् विशेष्यार्थः इति। परः कः अत्र विशेष्यभूतं यद्ब्रह्म तदेव परं तदर्थमेव एतेषां प्रयोगः। अतः परार्थाः इति परं तदेव विशेष्यं तादृशविशेष्यार्थाः इति। विशेष्यार्थमेव विशेष्यस्य स्वरूपबोधनायैव एतेषां प्रयोगः कृतः। अतः परार्थत्वाद् विशेष्यार्थः इति। अतः एकैको विशेषणशब्दः परस्परं निरपेक्षः ब्रह्मशब्देन सम्बध्यते। तर्हि कथम् एतानि त्रीणि सम्बध्यन्ते ब्रह्मणा इति चेत् एकैकोऽपि विशेषणशब्दः सत्यं ज्ञानम् अनन्तम् इति परस्परं निरपेक्षः परस्परं तेषां सम्बन्धो नास्ति तथा च निरपेक्षतया ब्रह्मशब्देन सम्बध्यते नाम स्वातन्त्र्येण तेषां विशेष्यपदेन साकं सम्बन्धः अन्वयः वर्तते इत्यर्थः। अनन्तरं विशेषणानां समत्वमस्ति अत्र इत्यर्थः। परस्परं तत्र गुणप्रधानभावः नास्ति। अयं गुणः अयं प्रधानः इति तेषां नास्ति समानत्वं तेषाम्। अतः समत्वात् परस्परं गुणप्रधानभावः नास्ति इति कृत्वा निरपेक्षतया ब्रह्मशब्देन विशेष्यपदेन एतानि सत्यादीनि सम्बध्यन्ते। सत्यं ब्रह्म ज्ञानं ब्रह्म अनन्तं ब्रह्म इति तदेव अत्र प्रदर्श्यते। कथं परस्परनिरपेक्षतया तेषां ब्रह्मपदेन साकं सम्बन्धः इति। सत्यं ब्रह्म ज्ञानं ब्रह्म अनन्तं ब्रह्म इति। यथा अन्यत्र लक्षणे तु तथा न भवति। नाम यथा रूपरहितत्वे सति तत्र स्पर्शवत्वम् इत्यत्र रूपरहितः वायुः स्पर्श अनन्तरम् इत्येवं रूपेण स्वातन्त्र्येण ब्रह्मणः स्वरूपं ते न बोधयन्ति। अतः अत्र तु सत्यादीनि पदानि स्वातन्त्र्येण ब्रह्मणि विशेष्यपदे अन्वयं प्राप्नुवन्ति। सत्यं ब्रह्म ज्ञानं ब्रह्म अनन्तं ब्रह्म इति। सत्यमिति इदानीम् एकैकस्यापि अर्थः उच्यते। तर्हि किमर्थम् एतानि पदानि आगतानि इति चेत् विशेषणानि स्वसजातीयेभ्यः विजातीयेभ्यः व्यावर्तनाय इत्युक्तम्। तथा च सत्यम् इत्युक्ते किं व्यावर्त्यते असत्यं व्यावर्त्यते असत्यं न ब्रह्म इति ज्ञायते। कुतः सत्यपदेन सत्यभिन्न अनृतस्य व्यावृत्तिर्भवति। एवमेव ज्ञानं ब्रह्म इत्यनेन किं व्यावर्त्यते अज्ञानं न ब्रह्म इति ज्ञायते। ज्ञानभिन्नं यत् अज्ञानं तन्न ब्रह्म इति तादृश अज्ञानस्य ब्रह्मत्वं वार्यते। अनन्तरम् अनन्तं ब्रह्म इत्युक्ते यत् शान्तम् अथवा यत् परिच्छिन्नं तादृशपरिच्छिन्नस्य ब्रह्मत्वम् अथवा ब्रह्मस्वरूपत्वम् अत्र निषिध्यते। अतः सत्यं ज्ञानम् अनन्तम् इति एकैकेनापि विशेषणेन अन्य तद्भिन्न असत्य अज्ञान अनन्तरं परिच्छिन्नस्य अत्र व्यावृत्तिः भवति। इदानीं तत् कथमिति ज्ञातव्यम्। तदानीं सत्यादिपदानाम् अर्थः ज्ञायते चेत् तत्र
व्यावृत्तिः केषां भवति इति ज्ञायते। सत्यमिति यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरति तत् सत्यम्। सत्यस्य लक्षणं वदन्ति। सत्यं नाम सर्वदा विद्यमानमिति ज्ञानं भवति। एवं खलु, सत्यं नाम सर्वदा विद्यमानं। तदेव उच्यते यद्रूपेण यन्निश्चितं, येन रूपेण यन्निश्चितं भवति तादृशनिश्चितस्वरूपं पुनः न व्यभिचरति चेत् तत् सत्यं भवति। यद्रूपेण यन्निश्चितं तद्रूपं व्यभिचरत् तदनृतम् इत्युच्यते। यद्रूपेण यन्निश्चितं तद्रूपं व्यभिचरत् तद् अनृतम्। कोऽर्थः? शुक्तिरजतम् इति दृष्टान्तं स्वीकुर्मः। शुक्तिरजतरूपदृष्टान्ते शुक्तिः शुक्तित्वेनैव ज्ञायते चेत् तत् कदापि तस्य व्यभिचारः न भवति, तस्य ज्ञानस्य व्यभिचारः न भवति। अर्थात् इयं न शुक्तिः इति ज्ञानं कदापि न भवति। शुक्तिः शुक्तिरेव ब्रह्मज्ञानपर्यन्तमपि। अतः एकरूपेण यद् ज्ञायते तद्रूपं तत् कदापि न जहाति चेत् तत् सत्यमित्युच्यते। तदेव शुक्तौ इदं रजतमिति गृहीतं। शुक्तिः रजतत्वेन गृहीता इति चिन्त्यताम् भ्रमस्थले। तच्च रजतम् इति ज्ञानं तु व्यभिचरति। इदं न रजतम् इति अनन्तरं बाधोत्तरकाले तस्य बाधः भवति, नाम यत् बाधकज्ञानम् उत्पद्यते ततः परं तु रजतज्ञानं बाध्यते। तर्हि यद्रूपेण यन्निश्चितं, रजतत्वेन रूपेण यन्निश्चितं तद्रूपं व्यभिचरति। अतः रजतं न अपि तु शुक्तिरेव इति व्यभिचारः तत्र वर्तते इति कृत्वा तदनृतम् इत्युच्यते। अनृतं नाम यन्निश्चितं पूर्वं यद्रूपेण तद् व्यभिचरति इति कृत्वा तस्य रूपस्य अनृतत्वम्, अर्थात् रजतम् अत्र अनृतं भवति। शुक्तिः शुक्तित्वेनैव गृह्यते चेत्, घटः घटत्वेनैव गृह्यते चेत्, घटरूपेणैव गृह्यते चेत् तदानीं तत् सत्यम्। अन्यरूपेण गृह्यते चेत् तदनृतं भवति, यतः अन्यरूपेण गृह्यमाणं पुनः तद् बाध्यते, बाधानन्तरं पूर्वरूपं तद् व्यभिचरति इत्यर्थः। अतः यद्रूपेण, सत्यं नाम कोऽर्थः? यद्रूपेण यन्निश्चितं तद्रूपं न व्यभिचरति तत् सत्यम्। यद्रूपेण निश्चितं यत् तद्रूपं व्यभिचरत् तद् अनृतम् इत्युच्यते। अतः विकारो अनृतम्। तर्हि अनृतं नाम किं भवति? यद्यद् विकारः, यद्यत् कार्यभूतं तत् सर्वम् अनृतम्। कुतः? कार्यं नाम कारणस्यैव परिणामविशेषः। कारणं मृत्तिका, कार्यं घटः, मृत्तिका घटरूपेण परिणता। तर्हि पूर्वं मृत्तिकारूपेण तद् निश्चितमासीत्, इदानीं तत्र घटरूपेण अयं घटः इति गृहीतः, किन्तु नाशानन्तरं तत् पुनः मृत्तिकात्वेन गृह्यते। अतः किं जातं? येन रूपेण निश्चितमासीत् तद्रूपं व्यभिचरति। अतः सर्वेपि विकाराः अन्ततो गत्वा अनृताः एव, अनृतस्वरूपाः एव। अतः सर्वेपि विकाराः कार्यं कारणापेक्षया अनृतं भवति। कारणं तु त्रैकालिकं भवति। तर्हि घटः स्व उत्पत्तेः प्राक् स्वनाशानन्तरं च घटत्वेन रूपेण न भवति, घटरूपेण न भवति इति कृत्वा यद्रूपेण यन्निश्चितं तद्रूपं व्यभिचरत् तदनृतम् इति लक्षणस्य लक्ष्यं भवति। अर्थात् घटः स्वरूपं जहाति, स्वरूपं नाम इदानीं घटरूपेण यदस्ति तद्रूपं जहाति, अतः व्यभिचरति इत्यर्थः। अतः घटः विकारः, अत एव तत् अनृतम् इत्युच्यते। तर्हि सर्वेपि विकाराः लोके विद्यमानाः विकारत्वेन रूपेण अनृताः एव। तर्हि सत्यं नाम किं भवति? कारणमेव सत्यं भवति। तर्हि कार्यकारणयोर्मध्ये समग्रम् इदं जगत् कार्यकारणात्मकमस्ति। तर्हि कार्यकारणयोः मध्ये कारणस्यैव सत्यत्वं, कार्यस्य तु अनृतत्वम् इति उपनिषद्येव वेदान्तेष्वेव श्रुतमस्ति। अतः विकारो अनृतम्। तत्र प्रमाणं प्रदर्श्यते। आचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यं। छान्दोग्योपनिषदि एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय, तत्र श्वेतकेतुं प्रति तस्य पिता पृच्छति, यस्मिन् ज्ञाते सति सर्वमिदं विज्ञातं भवति तद्वद इति।
तादृश एकविज्ञानेन सर्वस्यापि विज्ञानं भवितुमर्हति तत् किम् इति पृष्टे सति तदानीं पित्रा इदम् उदाहरणं दीयते वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् अर्थात् वाचा आरभ्यते मात्रं विकारः सर्वोऽपि विकारः अस्ति इति एवं रूपेण वर्तते इत्यादि व्यवहारभाक्त्वमेव वर्तते तस्य अपि तु तादृशरूपेण तस्य वर्तमानत्वं नास्ति अर्थात् सर्वदा वर्तमानत्वं नास्ति इत्यर्थः घटः घटरूपेण सर्वदा न भवति स्वकारणरूपं गच्छति स्वसृष्टेः प्रागपि कारणरूपेणैव आसीत् स्वनाशानन्तरमपि कारणे एव लीनतां गच्छति अतः मध्ये केवलं घटरूपेण भासते इति कृत्वा तत्र विकारस्य सर्वस्यापि अनृतत्वं तर्हि मध्ये घट इति यः व्यवहारः कृतः सः केवलं वाचा आरभ्यते मात्रं वाग्व्यवहारविषयत्वमेव वर्तते न तु तस्य स्वरूपेण वर्तमानत्वम् अतः वाचारम्भणं विकारः अपि च सः एकः विकारः कारणात् तस्य निष्पत्तिर्जाता वर्तते अतः विकारः नामधेयं नाममात्रं तत् इत्युक्ते तस्य शरीरमेव नाममात्रं भवति नामैव तस्य शरीरं भवति वस्तुतः तस्य सत्ता पार्थक्येन न वर्तते इत्यर्थः अनृतम् इत्यर्थः नाममात्रं नाम अनृतमेव तत् तथा च नामधेयं मृत्तिकेत्येव सत्यम् अर्थः घटमृत्तिकयोर्मध्ये मृत्तिका इत्येव सत्यं कारणस्यैव सत्यत्वं न तु कार्यस्य इत्युक्तं भवति कारणमेव सत्यं कारणमेव सत्यं चेत् समग्रस्यापि जगतः कार्यभूतस्य जगतः कारणं किं ब्रह्मैव कारणं तर्हि जगदिति केवलं नाम रूपं च तथा च अस्ति भाति प्रियं रूपं नाम चेत्यंशपञ्चकम् आद्यं त्रयं ब्रह्मरूपं जगद्रूपं ततोद्वयं नाम च रूपं च कार्यस्य भवति सर्वदा कारणे अविद्यमानः अयं धर्मः तर्हि कारणे अस्तित्वं भासमानत्वं प्रियत्वं भवितुमर्हति किन्तु कार्ये तु कश्चन विशेषः जायते स एव विशेषः नाम च रूपं च यत्र नाम च रूपं च भवति तदनृतम् इत्यर्थः तथा च नामरूपात्मना विशिष्टं यत् तद् विकारः अनृतम् अतएव कारणस्यैव सत्यत्वं श्रुत्या अत्र उपदिष्टमस्ति एतेन किं ज्ञायते एवं सदैव सत्यम् इत्यवधारणात् अर्थात् एवं सौम्य तदा स आदेशो भवति इति अग्रे श्रूयते एवं सौम्य स आदेशो भवति इत्युक्ते स आदेशः इत्युक्ते यस्मिन् ज्ञाते सति सर्वमिदं विज्ञातं भवति कारणे विज्ञाते सति कार्यं विज्ञातं भवति इति या प्रतिज्ञा सा प्रतिज्ञा एवं सौम्य स आदेशः आदेशः नाम आदिश्यते इति आदेशः ब्रह्म इत्यर्थः सदित्यर्थः सद् इति तत्र आरब्धमस्ति सदैव सौम्येदमग्रवासी सर्वत्रापि सच्छब्देन तत्र ब्रह्मैव स्वीकृतमस्ति तादृशं ब्रह्म आदेशशब्देन अत्र उच्यते एवं सौम्य स आदेशो भवति इत्यत्र एतद् ब्रह्मापि एवं रूपमेव अर्थात् सदैव सत्यम् इति अवधारणा कृता भवति इति अवधारणात् अतः सत्यं ब्रह्म इति ब्रह्म विकारान् निवर्तयति तर्हि एवं रूपेण सत्यमिति यद्विशेषणं तत्र तस्य विशेषणस्य इदं प्रयोजनं भवति किमिति सत्यं ब्रह्म इत्युक्ते सति विकारान् निवर्तयति तत् सत्यमिति दलम् विकारान् नाम अनृतात् कार्यभूतात् मिथ्याभूतात् सर्वस्मादपि ब्रह्म व्यावृत्तं भवति तादृशव्यावर्तकत्वं सत्यपदस्य वर्तते अतः सत्यं ब्रह्म इत्युक्ते कोऽर्थः असत्यं न ब्रह्म विकारी न ब्रह्म अनृतं न ब्रह्म मिथ्या न ब्रह्म इत्युक्तं भवति अतः कारणत्वं प्राप्तं ब्रह्मणः इदानीं किं जातं सत्यं ब्रह्म इत्युक्तं सत्यं ब्रह्म इत्युक्ते स्वातन्त्र्येण तत् अनृतात् विशेष्यते अनृतात् विशिनष्टि नाम अनृतविशेषात् तस्य स्वरूपं ज्ञातं तादृश असत्यत्वं अथवा असत्यं न ब्रह्म इति ज्ञातम् असत्यपदार्थात् विशेषेण ब्रह्मणः स्वरूपं ज्ञातं भवति किन्तु कारणत्वं प्राप्तं ब्रह्मणः इदानीं कुतः कारणस्यैव सत्यत्वं
तर्हि किं कारणस्य सत्यत्वम् इति यदि उच्यते, कारणत्वं यदि ब्रह्मणि स्वीक्रियते, तदानीं कारणत्वं नाम किं? कर्तृत्वं। कर्तृत्वं नाम प्रायः लोके कर्तृत्वम् अचेतनेष्वपि व्यवह्रियते। तर्हि कर्तृत्वं नाम कारकत्वं, कारणत्वं नाम कारकत्वं, यत्किञ्चित् कारकत्वं। तत्र यथा इदानीं कर्तृकारकः अपि भवितुमर्हति, अथवा कर्म अपि भवितुमर्हति, इत्येवं रूपेण कारकाणि सन्ति। तर्हि कारकत्वम् आगतम् इदानीं ब्रह्मणि। सत्यं ब्रह्म इत्युक्ते कारणत्वं, कारणत्वे सति कारकत्वं ब्रह्मणः, अत एव वस्तुत्वात् मृद्वदचिद्रूपता च। अपि च ब्रह्म वस्तु सर्वदा विद्यमानं तत् वस्तु, वस्तुत्वादेव तस्य अचिद्रूपता च आगता। अचिद्रूपता नाम यद्वस्तु तत् अचिद्रूपम् इति व्याप्तिर्वक्तुं शक्यते, वस्तुत्वादेव। यथा मृत्तिका, मृत्तिकापि वस्तु, अत एव मृत्तिका अचेतना। तद्वत् यद्यद्वस्तु तत्सर्वम् अनृतं, तत्सर्वम् अचेतनम् इति इदानीम् अचेतनत्वभ्रमः भवितुमर्हति ब्रह्मणि। तथा च वस्तुत्वात् मृद्वदचिद्रूपता च प्राप्ता, अतः इदमुच्यते ज्ञानं ब्रह्म इति। तदर्थम् इदमुच्यते ज्ञानम् इति विशेष्यते, अर्थात् अचेतनं न ब्रह्म इति अचेतनपदार्थेभ्यः, अचित् पदार्थेभ्यः व्यावर्तनाय ज्ञानमिति विशेषणं प्रयुज्यते। इतोपि वर्तते, अत्र अद्य समापयामः। शङ्का अस्ति चेत् पृच्छन्तु। पुनः महोदय, शङ्का नास्ति, किन्तु सत्यम् एव तात्पर्यम् भवति वा? सत्यम् एव ब्रह्म, ज्ञानम् एव ब्रह्म, तथा अनन्तम् एव ब्रह्म इति तात्पर्यं भवति वा? तात्पर्यं नाम सत्यं ब्रह्म इत्युक्ते असत्यं न ब्रह्म इति तात्पर्यम्। असत्यपदार्थाः ये सन्ति, अनृतपदार्थाः, तेषां ब्रह्मत्वं निराकृतं भवति। अतः एव इति शब्दस्य प्रयोगं कर्तुं शक्नुमः वा? एव इति पदस्यापि तदेव अर्थः भवति। अनृतपदार्थानाम् अब्रह्मत्वमेव उक्तं भवति। सत्यमेव ब्रह्म इत्युक्तेपि असत्यं न ब्रह्म इत्युक्तमेव भवति। अवधारणस्य सैव अर्थः, व्यावर्तकत्वम्। धन्यवादः। तर्हि समापयामः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।